एकोनपञ्चाशत् सर्गः सर्गं 49 रावणप्रभावदर्शनम्। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां राक्षो रक्षोऽधिपमवैक्षत। भ्राजमानं महार्हेण काञ्चनेन विराजता मुक्ता जालावृतेनाथ मुकुटेन महाद्युतिं वज्रसंयोगसंयुक्तैः महार्हमणिविग्रहैः हैमैराभरणैश्चित्रैः मनसेव प्रकल्पितैः महार्हक्षौमसंवीतं रक्तचन्दनरूषितं स्वनुलिप्तं विचित्राभिः विविधाभिश्च भक्तिभिः विवृतैर्दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रैः प्रलम्बदशनच्छदैः शिरोभिर्दशभिर्वीरं भ्राजमानं महौजसं नानाव्यालसमाकीर्णैः शिखरैरिव मन्दरं नीलाञ्जनचयप्रख्यं हारेणोरसिराजता पूर्णचन्द्राभवक्त्रेण सबलाकमिवाद्भुतं बाहुभिर्बद्धकेयूरैः चन्दनोत्तमरूषितैः भ्राजमानाङ्गदैर्पीणैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे शूपविष्टं वरासने अलङ्कृताभिरत्यर्थं प्रमदाभिः समन्ततः वालव्यजनहस्ताभिः आरात् समुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैः निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिः चतुर्भिर्बलदर्पितैः कृत्स्नः परिवृतो लोकः चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैः अन्यैश्च शुभबुद्धिभिः अन्वास्यमानं रक्षोभिः सुरैरिव सुरेश्वरम् अपश्यद्राक्षसः पतिं हनुमानतितेजसं विष्टितं मेरुशिखरे सतोऽयमिव तोयदं सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोऽधिपमवैक्षत। भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यम् अहो सत्त्वमहो द्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयं राक्षसेश्वरः स्यादयं सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोककुत्सितैः तेन बिभ्यति खल्वस्मान् लोकाः सामरदानवाः अयं ह्युत्सहते क्रुद्धः कर्तुमेकार्णवं जगत् इति चिन्तां बहुविधाम् अकरोन्मतिमान् हरिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 49 सर्गः।